इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका निधिः तिवारी। आदौ मुख्यवार्ताः। इस्राएल देशेन लेबनानस्य हिजबुल्ला आतंकी समूहाय फिलिस्तीने सम्मिलितुं संचेतना प्रदत्ता। 500 जनाः मारिताः आक्रमणे। अफगानिस्तान देशे अद्य सुदृढ भूकम्पेन मृतकानां संख्या संवर्ध्य 2000 जाता। सिक्किम राज्ये सहसागतेन जलप्लावनेन मृतकानां संख्या सम्प्रति संवर्ध्य 32 जाता, यस्मिन् नवभारतीय सैनिकाः समाविष्टाः सन्ति। 22,100 जनाः सम्प्रत्यपि विलुप्ताः सन्ति। भारतीय वायुसेना अद्य स्वकीयम् 91तमं वार्षिकोत्सवम् उत्तरप्रदेशस्य प्रयागराज नगरे आमानयति। राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च शुभकामनाः प्रदत्तवन्तः। रक्षामन्त्री राजनाथसिंहः श्वः आरभ्य अस्य मासस्य 12 दिनाङ्कं यावत् इटली फ्रांसयोः यात्रायां भविष्यति। अपि च क्रिकेट प्रतिस्पर्धायां ICC इति क्रिकेट विश्वचषक प्रतिस्पर्धायां चेन्नई नगरस्य MA चिदम्बरम क्रीडाङ्गणे भारतम् ऑस्ट्रेलिया देशं विरुध्य क्रीडति। अथ वार्ताः विस्तरेण। इस्राएल हमास देशयोर्मध्ये प्रचल्यमाणायाः चिन्तायाः मध्ये लेबनानस्य हिजबुल्ला समूहेन अद्य इस्राएल इत्यत्र 3 स्थानेषु 12 प्रक्षेपणशस्त्राणि प्रक्षेपितानि। एतानि प्रक्षेपणशस्त्राणि इस्राएलस्य नियन्त्रितेषु गोलानस्य पर्वतेषु अपि प्रक्षेपितानि। हिजबुल्ला समूहेन समुदीरितं यत् एतानि आक्रमणानि फलस्तीनस्य समर्थने कृतानि। इस्राएल इत्यनेनापि प्रत्युत्तरे लेबनान इत्येतस्य स्थानेषु आक्रमणं कृतम्। अत्रावधौ इस्राएलस्य प्रधानमन्त्री बेंजामिन नेतन्याहू गजाक्षेत्रं निर्जनक्षेत्रे परिवर्तयितुं संचेतना प्रदत्तवान्। इस्राएल देशे हमास इत्येतस्य आक्रमणे मृतानां संख्या संवर्ध्य 300 जातम्। 1500 जनाः व्रणिताः जाताः। इस्राएल सेनया गजापट्टिकायां हमास सैनिकानां 7 परिसराः, 4 क्रियान्वय केन्द्राणि च चिह्ने सन्ति, यस्मिन् 300,200 जनाः मारिताः। इस्राएलस्य प्रधानमन्त्री बेंजामिन नेतन्याहू हमासस्य निन्दां कुर्वन् युद्धस्य घोषणा कृता अस्ति। अत्रान्तरे विश्वस्य प्रमुखनेतारः हमास आतंकवादिनां इस्राएल देशे आक्रमणस्य निन्दां कृतवन्तः। प्रधानमन्त्री नरेन्द्र मोदी इस्राएल देशेन सह ऐक्यभावं प्रदर्शितवान्। उक्तवान् च यत् संकटस्य अस्मिन् समये भारतस्य संवेदना इस्राएल देशस्य निर्दोष पीडितैः परिजनैः च सह वर्तते। अमेरिकायाः राष्ट्रपति जो बाइडेनः उक्तवान् यत् आतंकवादः केनापि प्रकारेण तर्कयुक्तो नैव विद्यते। ब्रिटेनस्य च प्रधानमन्त्रिणा ऋषि सुनकेनापि आक्रमणे आश्चर्यं प्रकटितम्। अफ्रीकीय संघायोगः संघर्ष समाप्तेः साग्रहं कृतवान्। अफगानिस्तान देशे अद्य तालिबानस्य एकः प्रवक्ता संसूचितवान् यत् सुदृढ भूकम्पेन मृतकानां संख्या संवर्ध्य 200 जाता। 20 वर्षेषु आगतेषु घातक भूकम्पेषु अन्यतमः अस्ति। स्थानीय अधिकारिणः अनुसारेण मृतकानां संख्या सम्प्रति अनुमानिता नास्ति, यतोहि केचन जनाः विलुप्ताः सन्ति। संयुक्त राष्ट्र मानवीय कार्य समन्वय कार्यालयानुसारेण एतेन भूकम्पेन 65,400 भवनानि विनष्टानि जातानि, तत्रैव 35,100 भवनानि क्षतिग्रस्तानि जातानि। अत्रान्तरे तालिबानेन स्थानीय संगठनैः आग्रहः निवेदितः यत् ते व्रणितानाम् उपचाराय आश्रय प्रदानं कुर्वन्तु, सहैव जीवितानां जनानां कृते भोजन प्रदानं कुर्वन्तु इति। विश्व स्वास्थ्य संगठनेन प्रोदीरितं यत् संगठन सम्बद्धानि रुग्ण वाहनानि प्रभावितेभ्यः जनेभ्यः उपलब्धानि सन्ति। अवधेयं वर्तते यत् ह्यः हेरातस्य पश्चिमनगरे 40 किलोमीटरमितं दूरे 6.3 तीव्रगत्या भूकम्पः तत्र आगतः।
प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज़ ऑन AIR इति चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। भारतीय वायुसेना अद्य स्वकीयम् 91तमं वार्षिकोत्सवम् आमानयति। उत्तरप्रदेशस्य प्रयागराज नगरे अत्रावसरे भारतीय वायुसैन्यबलेन प्रयागराजस्थे बमरौली वायुसेना केन्द्रे भव्य सञ्चलनस्य आयोजनं कृतम्। वायुसेना प्रमुखेण वायुप्रमुख अधिकारिणा VR चौधरी इत्यनेन सेनायाः भव्य सञ्चलनस्य समीक्षा विहिता। अत्रावसरे स्थलसेना प्रमुखः जनरल अनिल चौहानः, जनरल ऑफिसर इन कमांड इत्येषः एयर मार्शल RGK कपूरश्च उपस्थिताः आसन्। आकाशवाण्याः वार्ताहरः संसूचितवान् यत् वायुसेना प्रमुखः VR चौधरी एकस्मिन् सञ्चलने वायुसेनायाः नवीनध्वजस्य अनावरणं कृतवान्। अस्य वर्षस्य वायुसेना दिवसस्य विषयो वर्तते भारतीय वायुसेना वायुशक्तिः सीमा रहिता। राष्ट्रपति पदासीना द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखडः, प्रधानमन्त्री च नरेन्द्र मोदी वायुसेना दिवसावसरे वायुसैनिकेभ्यः तेषां च कुटुम्बकेभ्यः शुभकामनाः प्रदत्तवन्तः। रक्षामन्त्री राजनाथ सिंहः श्वः आरभ्य अस्य मासस्य 12 दिनाङ्कं यावत् इटली फ्रांसयोः यात्रायां भविष्यति। यात्रायाः प्रथमे चरणे श्रीसिंहः इटली देशस्य रक्षामन्त्रिणा गाइडो क्रिस्टो इत्यनेन समं मेलनं करिष्यति। अस्मिन् वर्षे मार्च मासे इटली देशस्य प्रधानमन्त्रिणः भारतयात्रावधौ उभयोः देशयोः मध्ये सम्पर्काणां सीमा रणनीतिकसहभागितां यावत् संवर्धिता। यात्रायाः द्वितीय चरणे श्रीसिंहः पेरिस नगरे फ्रांसस्य रक्षामन्त्रिणा सेबस्टियन लोकार्नो इत्यनेन सह पञ्चमा वार्षिक रक्षावार्तां करिष्यति। उभौ देशौ साम्प्रतिके समये रणनीतिक सहभागितायाः 25तमं वार्षिकोत्सवम् आमानितवन्तौ। प्रधानमन्त्री नरेन्द्र मोदी अद्य चीनस्य हांगचौ नगरे एशियाई क्रीडासु भारतीय दलेन 70,100 पदकानां समुपलब्धौ प्रसन्नताम् अभिव्यक्तवान्। एकस्मिन् सामाजिक अन्तर्जालपटल सन्देशे असौ विजेतृभ्यः वर्धापनानि प्रदत्तवान्। उक्तवान् च यत् एशियाई क्रीडासु भारताय इयम् ऐतिहासिकी उपलब्धिः अस्ति। सम्पूर्णराष्ट्रं प्रसन्नो वर्तते यत् अस्माकं क्रीडकैः साम्प्रतं यावत् सर्वाधिकानि 70,100 पदकानि विजितानि, यस्तु विगतेषु 60 वर्षेषु अधुना पर्यन्तं सर्वश्रेष्ठ प्रदर्शनम् अस्ति।